प्रदातस्ते वेङ्कटेशाय नमः ओम् जानरग्नमुद्भूत पौत्रिणस्ते वेङ्कटेशाय नमः ओम् कूर्ममूर्तरस्ते वेङ्कटेशाय नमः ओम् किन्नरद्वन्द्वसापान्त प्रधात्रस्ते वेङ्कटेशाय नमः ओम् विभवस्ते वेङ्कटेशाय नमः ओम् वैकानस मुनिश्रेष्ठ पूजितादस्ते वेङ्कटेशाय नमः ओम् सिंहाचल निवासादस्ते वेङ्कटेशाय नमः ओम् श्रीमन्नारायणादस्ते वेङ्कटेशाय नमः ओम् सद्भक्त नीलकण्ठार्च नृसिंहादस्ते वेङ्कटेशाय नमः ओम् कुमुदाक्षकर श्रेष्ठ सैनापत्य प्रदादस्ते वेङ्कटेशाय नमः ओम् दुर्मेध प्राणगत्रस्ते वेङ्कटेशाय नमः ओम् श्रीधरादस्ते वेङ्कटेशाय नमः ओम् क्षत्रियान्तक रामादस्ते वेङ्कटेशाय नमः ओम् मत्स्यरूपादस्ते वेङ्कटेशाय नमः ओम् पाण्डवारिप्रगत्रस्ते वेङ्कटेशाय नमः ओम् श्रीकरादस्ते वेङ्कटेशाय नमः ओम् उपत्यका प्रदेशस्थ शङ्करध्यातमोत्तरस्ते वेङ्कटेशाय नमः ओ रुक्माब्ज सरसे कोल लक्ष्मीकृतरपस्मिनस्ते वेङ्कटेशाय नमः ओ लसल्लक्ष्मीकराम्बोध दत्तकल्कार कसरदस्ते वेङ्कटेशाय नमः ओम् शालग्रामनिवासादस्ते वेङ्कटेशाय नमः ओम् सुखदृग्गोचरादस्ते वेङ्कटेशाय नमः ओम् नारायणार्थिताशेषजनतकुशदादस्ते वेङ्कटेशाय नमः ओम् मृगदार्शिकादस्ते वेङ्कटेशाय नमः ओम् वृषभासुरहारिणस्ते वेङ्कटेशाय नमः ओम् अञ्जनागोत्रपतस्ते वेङ्कटेशाय नमः ओम् ऋषभाचलवासिनस्ते वेङ्कटेशाय नमः ओम् अञ्जनासुतदात्रस्ते वेङ्कटेशाय नमः ओम् माधव्यागहारिणस्ते वेङ्कटेशाय नमः ओम् प्रियङ्गप्रियभक्षादस्ते वेङ्कटेशाय नमः ओम् श्वेतकोलभरादस्ते वेङ्कटेशाय नमः ओम् नीलदानपदोदारासेकदेकोद्भवादस्ते वेङ्कटेशाय नमः ओम् शङ्करप्रियमित्रादस्ते वेङ्कटेशाय नमः ओम् चोळपुत्रप्रियादस्ते वेङ्कटेशाय नमः ओम् सुधर्मणे सुतेतम्यप्रदात्रस्ते वेङ्कटेशाय नमः ओम् मधुगाधरस्ते वेङ्कटेशाय नमः ओम् कृष्णाख्यविप्रभेदान्तदेशिकत्वप्रदादस्ते वेङ्कटेशाय नमः ओम् वराहाचलनाथादस्ते वेङ्कटेशाय नमः ओम् बलभद्रादस्ते वेङ्कटेशाय नमः ओम् त्रिविक्रमादस्ते वेङ्कटेशाय नमः ओम् महदस्ते वेङ्कटेशाय नमः ओम् ऋषिकेशादस्ते वेङ्कटेशाय नमः ओम् अच्युतादस्ते वेङ्कटेशाय नमः ओम् नीलाद्रिनिलदादस्ते वेङ्कटेशाय नमः ओम् क्षीराब्धिनाथादस्ते वेङ्कटेशाय नमः ओम् वैकुण्ठाचलवासिनस्ते वेङ्कटेशाय नमः ओम् मुकुन्दादस्ते वेङ्कटेशाय नमः ओम् अनन्तादस्ते वेङ्कटेशाय नमः ओम् विरिञ्चाभ्यर्थितानीत सौम्यरूपादस्ते वेङ्कटेशाय नमः ओम् सुवर्णमुकरे स्तातमनुजाभीष्टराजनस्ते वेङ्कटेशाय नमः ओम् हलाजुत जगत्तीर्थ समस्त फलदाजनस्ते वेङ्कटेशाय नमः ओम् गोविन्दादस्ते वेङ्कटेशाय नमः ओम् श्रीनिवासादस्ते वेङ्कटेशाय नमः ओम् श्रीपद्मावते समेतस्ते श्रीनिवासपरब्रह्मणे नमः ओम् श्रीलक्ष्मी वेङ्कटेशार्पणमस्तु ओम् श्रीरे नमः ओम् लोकधात्रे नमः ओम् ब्रह्ममात्रे नमः ओम् पद्मनेत्राधि नमः ओम् पद्ममुखे नमः ओम् प्रसन्नमुख पद्मादे नमः।